वो नमो नमः तवाभ्यः सवावदेभ्यश्च वो नमो नमः वो नमो नमः देभ्यो भ्रातपतिभ्यश्च वो नमो नमः देभ्यो गणपतिभ्यश्च वो नमो नमः विलोमेभ्यो मत्स्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः दक्षभ्यो दशकालेभ्यश्च वो नमो नमः कुलालेभ्यः करमालेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निहारो रेश्म्याय नमः नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय सहस्राणि सहस्रधा बाहवोस्तव हेतयः आसामीजानो भगवः फलानीनामुखाकृते सहस्राणि सहस्रयो ये रुद्रादिभूम्याम् ईशानोदाश्रयो जने वदन्वानि दन्वधि तस्मिन् महत्यर्णवेऽन्तरिक्षे भवानि वन्दनामहे सुरन्तिं वर्षवर्धनम् नमो रुद्राय विष्णवे पशुपतये मृत्युर्विद्ये तथातना ओम शांति शांति शांति।